नमस्कारः। कथां पठाम। अद्य कक्षायाः शीर्षकं प्रामाणिकता स्वस्य फलम् आनयति। एकस्मिन् लघुग्रामे काष्ठकर्तकः निवसति। सः स्वकार्ये निष्कपटः, अतीव प्रामाणिकः च अस्ति। प्रतिदिनं समीपस्थं वनं गत्वा वृक्षान् चित्वा ततः काष्ठानि ग्रामे आनयति। धनार्थं वणिकं प्रति विक्रीयति। सः स्वस्य सरलजीवने सन्तुष्टः अस्ति। एकदा नद्याः समीपे वृक्षं चिनोति। तदा तस्य परशुः हस्तात् स्खलित्वा नद्यां पतति। नदी अतीव गभीरा अस्ति। सः स्वयमेव तां पुनः प्राप्तुं न शक्नोति। तस्य एकैव परशुः आसीत्, यः अपि नदीं गच्छति। सः अतीव चिन्तितः अस्ति। सः अतीव दुःखितः भूत्वा देवीं प्रार्थयति। देवी तस्य पुरतः आगत्य तं पृच्छति, पुत्र, किमर्थं चिन्तितः असि? काष्ठकारः समस्यां व्याख्याय देवीं स्वस्य परशुं पुनः प्राप्तुं याचते। देवी जले हस्तं स्थापयित्वा रजतपरशुं बहिः आकृष्य, किम् एषः तव परशुः इति सा पृच्छति। काष्ठकारः परशुं दृष्ट्वा न इति वदति। अतः सा पुनः जले गभीरं हस्तं स्थापयित्वा सुवर्णपरशुं दर्शयित्वा, यत् भवतः परशुः वा इति पृच्छति। काष्ठकारः परशुं दृष्ट्वा न इति वदति। देवी कथयति, पुनः पश्य पुत्र, अयं सुवर्णपरशुः अतीव बहुमूल्यः। किम् एषः निश्चयेन भवतः न अस्ति? काष्ठकारः वदति, न देवी, सुवर्णपरशुना वृक्षान् छिन्दितुं न शक्नोमि। देवी पुनः अन्ते जले हस्तं स्थापयित्वा तस्य लोहकुठारं बहिः निष्कास्य पृच्छति, किम् एषः भवतः परशुः अस्ति? एतस्मै काष्ठकारः वदति, आम्, एतत् मम, धन्यवादः। तस्य प्रामाणिकतया देवी अतीव प्रभाविता अस्ति। अतः तस्य प्रामाणिकतायाः पुरस्काररूपेण लोहकुठारम् अन्यद्वयं परशुं च ददाति। नीतिः। धर्मेणैव धनं लभ्यं, धर्मात् प्रतिरुत्तमा। धर्मेणैव च यत्नेन मोक्षमार्गो विधीयते। धन्यवादः।